सकलमति संधाय भुवनम् स्थितत्तत्सिद्धि प्रसव परतंत्रैः पशुपतिः पुनस्तत् निर्बन्धात् अखिल पुरुषार्थैक घटना स्वतंत्रं ते तंत्रं क्षितितलमवातीतरदिदम् शिवशक्तिः कामक्षितिरधर विशीत किरणः स्मरोहं सश्चक्रस्तदनुच परामारहरयः अमीहृल्लेखाभि त्रिसृभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवता स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनो निधायैके नित्ये निरवधि महाभोगरसिका भजन्ति त्वां चिन्तामणि गुणनिबद्धाक्षवलया शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगम् तवात्मानं मन्ये भगवति नवात्मानमनघम् अतःशेषशेषि त्वयमुभयसाधारणतया स्थितः सम्बन्धो वां समररसपरानन्दपरयो मनस्त्वं व्योमत्वं मरुदसि मरुत्सारधिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां नहि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृषे ज्ञाचक्रस्तं तपनशशिकोटिद्युतिधरम् परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यं भक्त्या रविशशिशुचीनाम विषये निरालोके अलोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकम् शिवं सेवे देवीम् अपि शिवसमानव्यवसिता ययोः कान्त्या यान्त्याः शशिकिरणसारूप्यसरणे विधूतां तद्ध्वान्ता विलसति चकोरीव जगति समुन्वीलत्संवित् कमलमकरन्दैकरसिकम् भजेहं सद्वन्द्वं किमपि महतां मानसचरम् यदा लापादष्टादशगुणितविद्या परिणते यथा दत्ते दोषाद्गुणमखिलमद्भ्यपय इव तव स्वाधिष्ठाने
उतवहमधिष्ठाय निरतम् तमीडे संवर्तम् जननि महतिं तां च समया यदा लोके लोकान् दहति महति क्रोधकलिते दयात्राया दृष्टिः शिशिरमुपचारं रचयति तटित्वं तं शक्त्यातिमिरपरिपन्धिस्मरणय स्फुरन्नानारत्नाभरणपरिणतेन्द्रधनुषम् तव श्यामं मेघं कमपि पणिपूरैकशरणम् निषीदे वर्षं तं हरमिहिरतप्तं त्रिभुवनम्